भक्तमेव मनघं ब्रह्मस्वरूपं मुदा वन्दे यज्ञपुरुषदासचरणं श्रीयोगिराजं तथा वन्दे श्रीप्रमुखं महन्तगुणिनं मोक्षाय भक्त्या सदा शांतिपाठः। सर्वत्र शांति प्रसरे तेरी भावना સાથે આપણે વૈદિક શાંતિ પાઠ બોલીએ। હરિ ઓમ દ્યૌઃ શાંતિરંતરિક્ષગો શાંતિઃ પૃથિવી શાંતિરાપઃ શાંતિરોષધયઃ શાંતિઃ વનસ્પતયઃ શાંતિર્વિશ્વે દેવાઃ शांतिर्ब्रह्म शांतिः सर्वगु शांतिः शांतिरेव शांतिः सामा शांतिरेधि जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो वयन्नः पशुभ्यः विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रं तन्न आसुव। ओम शांतिः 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 सुशांतिर्भवतु सर्वारिष्ट शांतिर्भवतु। स्वस्ति वाचनम्। हरिः ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनु भिर्व्यसेमहि देवहितं जदायुः। कंकणबंधनम्। सर्वे यजमानो અરસપરસ એકબીજાના જમણા હાથે નાળા છડી બાંધશે।